श्रीदुण्डिराजभुजङ्गप्रयातस्तोत्रम्। उमाङ्गोद्भवं दन्त्रिवक्त्रं गणेशं भुजाङ्कङ्कणैः शोभनं धूम्रकेतुं गले हारमुक्तावलीशोभितं तं नमो ज्ञानरूपं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकाले स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्ध्ये नमो बुद्धिकान्तं गणेशं नमस्ते। महासुन्दरं वक्त्रचिह्नं विराटं चतुर्धाभुजं चैकदन्तैकवर्णम् इदं देवरूपं गणं सिद्धिनाथं नमो बालचन्द्रं गणेशं नमस्ते। ससिन्दूरसत्कुङ्कुमैस्तुल्यवर्णः स्तुतैर्मोदकैः प्रीयते विघ्नराजः महासङ्कटच्छेदकं धूम्रकेतुं नमो गौरीपुत्रं गणेशं नमस्ते। यथा पातकच्छेदकं विष्णुनाम तथा ध्यायतां शङ्करं पापनाशः यथा पूजिते षण्मुखे शोकनाशो नमो विघ्ननाशं गणेशं नमस्ते। सदा सर्वदा ध्यायतामेकदन्तं सुसिन्दुरूकं पूजितं रक्तपुष्पैः सदा चर्चितं चन्दनैः कुङ्कुमाक्तं नमो ज्ञानरूपं गणेशं नमस्ते। नमो गौरिकार्कभजापत्यतुभ्यं नमो ज्ञानरूपिन् नमः सिद्धिकान्त नमो ध्येयपूज्याय हे बुद्धिनाथ सुरस्त्वां भजन्ते गणेशं नमस्ते। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या प्रभाते जपे नित्यमेकाग्रचित्तः क्षयं यान्ति विघ्नादिशः शोभयन्तं नमो ज्ञानरूपं गणेशं नमस्ते। इति श्रीदुण्डिराजभुजङ्गप्रयातस्तोत्रम्।